कलिंगसाहसिकः इत्यादौ कलिंगादिशब्दः देशविशेषरूपादि आदिरूपे स्वार्थे असंभवन् यया शब्दशक्त्या स्वसंयुक्तान् पुरुषादीन् प्रत्याययति यया च गंगायां घोषः इत्यादौ गंगादिशब्दः जलमयादिरूप अर्थवाचकत्वात् प्रकृते असंभवन् स्वस्य सामीप्यादि संबंध संबंधिनं तटादिं बोधयति सा शब्दस्य अर्पिता स्वाभाविकेतरा ईश्वरानुद्भाविता वा शक्तिः लक्षणा नाम। कलिंगसाहसिकः इत्यादौ देशरूपार्थे यः मुख्यः अर्थः लभ्यते सः अर्थः तत्र प्रकृते न संभवति, सः न स्वीक्रियते, यदि स्वीक्रियते वाक्यार्थः न भवति। तस्मात् कलिंगदेशेन साकं संयोगसम्बन्धेन सम्बद्धं तद्देशवासिनं सूचयति, लक्षयति। गंगायां घोषः इत्यत्र गंगाप्रवाहे घोषः इति अर्थः यदि स्वीक्रियते, गंगाशब्दस्य प्रवाहरूपः अर्थः मुख्यत्वेन यदि स्वीक्रियते, मुख्यः अर्थः यदा स्वीक्रियते तदा वाक्यार्थः न भवति, योग्यताभावात्। तस्मात् सामीप्यसम्बन्धेन तीररूपार्थं प्रतिपादयामि गंगाशब्दः। तदेव सः उक्तवान्, गंगादिशब्दः जलमयादिरूप अर्थवाचकत्वात् प्रकृते न संभवति। जलमय नाम जलप्रवाहः, सः अर्थः प्रकृते असंभवन् सामीप्यादिसम्बन्धसम्बन्धिनं तटादिं बोधयति। सामीप्यादिसम्बन्धेन सम्बद्धं तीरादिरूपमर्थं प्रतिपादयति। सा शब्दस्य अर्पिता, अर्पिता नाम वक्त्रा एव तत्र अर्पिता, समारोपिता। वक्ता एव तादृशीं शक्तिं शब्दे आरोपितवान्। शब्दस्य अर्पिता स्वाभाविकेतरा, स्वाभाविकशक्तितः भिन्ना, सहजा शक्तिर्नास्ति, एषा कृत्रिमा शक्तिः। अतएव ईश्वर अनुद्भाविता वा इत्यपि उक्तम्। ईश्वरेण उद्भाविता शक्तिरभिधा भवति, ईश्वर अनुद्भाविता वा शक्तिः लक्षणा नाम। पूर्वत्र हेतु रूढि, पूर्वत्र लक्षणायाः प्रवृत्तौ अर्थात लाक्षणिकवाक्यविन्यासः वक्त्रा कृतः अस्ति, तत्र हेतुः कः? रूढिः। रूढिः इति शब्दस्य किं तात्पर्यं किं? प्रसिद्धिः। प्रसिद्धिः कथं भवति? अनादिकालात् प्रयोगप्राचुर्येण भवति प्रसिद्धिः। प्रयोगप्राचुर्यं प्रसिद्धिः। उत्तरत्र, उत्तरत्र नाम गंगायां घोषः इत्युदाहरणे। गंगा तटे घोषः इति प्रतिपादनालभ्यस्य शीतत्वपावनत्वातिशयस्य बोधनरूपं प्रयोजनं हेतुं विना अपि यस्य कस्यचित् सम्बन्धिनो लक्षणे अतिप्रसंगः स्यात्। बोधनरूपं प्रयोजनं। विरामः अस्ति वा? अस्ति। तत्र विरामः नास्ति। विरामः आवश्यकः अस्ति। यत्र न कर्तव्यः तत्र करोतु, यत्र न कर्तव्यः तत्र न। पूर्वं तथैव खलु, यत्र विरामः न कर्तव्यः तत्र कर्तनं करोति। विरामः भवेत्, अत्र विरामः नास्ति। प्रयोजनं हेतुं विना पुनः अग्रे अग्रे गच्छति। गंगातटे घोषः इति प्रतिपादनलभ्यस्य
शीतत्वपावनत्वातिशयस्य बोधनरूपं प्रयोजनम्। द्वितीयवाक्ये प्रयोजनं किम्? गंगातीरे घोषः इति स्वीकारे जाते सति तथा तादृशप्रतिपादनेन किं लभ्यते? शीतत्वपावनत्वातिशयः लभ्यते। कस्य? ग्रामस्य घोषस्य शीतत्वपावनत्वादिरूपः अर्थः लभ्यते। ओ ग्रामः अपि शीतत्वपावनत्वादिमान्। अतो हि तत्र वाक्यविन्यासात् पूर्वं प्रसङ्ग एव तथा अस्ति। मम ग्रामः कीदृशः इति वर्णनीयमस्ति तेन। मम ग्रामः एवमस्ति, शीतत्वपावनत्वादिमान् मम ग्रामः इति वक्तव्यमस्ति। तस्य बोधनमेव प्रयोजनम् अत्र। शीतत्वपावनत्वादिरूपम् अर्थं मनसि कृत्वा एव ईदृशं वाक्यविन्यासं वक्ता करोति। अर्थात् शीतत्वपावनत्वादिरूपार्थबोधनम् एव अत्र प्रयोजनं, फलं, वाक्यस्य फलं तदेव। अर्थात यत्किंचित् फलं मनसि अस्ति चेत् एतन्मया प्रतिपाद्यम् इति चेत् लक्षणारूपवाक्यविन्यासः भवति। वक्ता तादृशवाक्यविन्यासं करोति, अथवा रूढिः अस्ति चेदपि तादृशवाक्यविन्यासं करोति। तादृशवाक्यविन्यासः इति कुतः उच्यते? तादृशवाक्यविन्यासः नाम तत्र मुख्यार्थः भज्यते। मुख्यः अर्थः प्रतिपाद्यमानः एव अपगतो भवति, न स्वीक्रियते, तिरस्क्रियते। मुख्यार्थवादस्य भङ्गः यथा स्यात् तथा एव वाक्यविन्यासः भवति, यत्किञ्चित् प्रयोजनं मनसि अस्ति चेत्। तो हि मुख्येन अर्थेन तादृशं प्रयोजनं न भवति। मुख्येन अर्थेन प्रतिपाद्यते चेत् इफेक्टिव् न भवति, श्रोतुः हृद्यं न भवति। अस्माकं ग्रामः शीतत्वपावनत्वादिधर्मवान् इति उच्यते चेत् परिणामः सम्यक् न भवति। अस्माकं ग्रामः गङ्गायामस्ति, परिणामः भवति। एषः अत्यन्तं शूरः न परिणामः। तादृशाः शूराः तत्रापि सन्ति, एवमपि कथयन्ति केचन, पुनः झटिति कथयन्ति। अयं सिंहः अस्ति एवम् उक्ते सति शौर्यं परिणामातिशयेन बोध्यते। अयं शूरः इत्यत्रापि शौर्यमेव बोध्यते पर्यन्तम्। अयं सिंहः इति उच्यते चेदपि शौर्यमेव पर्यन्ते बोध्यते, किन्तु बोधने परिणामातिशयः अस्ति। वक्तुः हृदये तत् सम्यक् लगति। तदर्थं तादृशवाक्यविन्यासं तादृशवाक्यविन्यासे क्रियमाणे मुख्यार्थः त्यक्तव्यो भवति। मुख्यार्थस्य भङ्गः अनिवार्यः। कदाचित् रूढिः अस्ति चेत् मुख्यस्य अर्थस्य भङ्गप्रसङ्गः भवति, अथवा प्रयोजनमस्ति चेत् मुख्यार्थभङ्गः यथा स्यात् तथैव वाक्यविन्यासः क्रियते, वक्तव्यः। एवं लक्षणायाः प्रवृत्तौ प्रधानतया हेतुद्वयं मूलतः रूढिः प्रयोजनं। रूढिं वा प्रयोजनं वा आश्रित्य मुख्यस्य अर्थस्य भङ्गः यथा स्यात् तथा वाक्यविन्यासः भवति। अत्र तथैव प्रसङ्ग एव तथा अस्ति। अस्माकं ग्रामः घर्मकाले अपि वायुकारणात् शीतलः भवति, तथा घर्मः न अनुभूयते। पुनः तत्र किञ्चित् शिवमन्दिरं वा किमपि अस्ति ग्रामे, तस्मात् बहु पवित्रमस्ति अस्माकं ग्रामः। बहवः ग्रामाः इत्थं न वर्तन्ते इति सः उक्तवान्। श्रोता उक्तवान्, अस्माकं ग्रामः गङ्गायामस्ति,
तेन शीतत्वमपि प्रतिपादितं जातं, पावनत्वमपि प्रतिपादितं जातं। गङ्गायामस्ति वा तिरस्कारः न जातः वाक्यस्य, मुख्यस्य अर्थस्य तु जातः, वाक्यस्य न जातः तिरस्कारः। गङ्गायां घोषः, गङ्गा प्रवाहे यादृशं शैत्यं भवति, तत् शैत्यं ग्रामेपि स्यात् तर्हि गङ्गायामेव अस्ति चेत्, तस्मात् सः ग्रामः अत्यन्तं शीतलः पुनः पवित्रः पावनः अस्ति। तर्हि शीतत्वपावनत्वादिरूपार्थप्रतिपादनमत्र प्रयोजनं, तत् मनसि कृत्वा वक्ता तादृशं वाक्यम् उक्तवान्, येन मुख्यस्य अर्थस्य भङ्गः भवति। वृथा किमपि मनसि किमपि कृत्वा उच्यते चेत् औचित्येन तत् कर्तव्यं भवति, सम्बन्धः आवश्यकः। अन्यथा येन केनचित् वाक्येन यः कश्चन अर्थः मया इष्यते इति ब्रूयात्, वृष्टिः भवति इत्यस्य तात्पर्यं देवपूजा करणीया, अरे कः सम्बन्धः? मुख्यार्थभङ्गः भवति, अस्मादेवं स्वीकरणीयम्। किं सम्बन्धः कः, किम् अस्ति, औचित्यं किम्, प्रयोजनं कथञ्चित् कल्पयितुं न शक्यं। येन केनचित् वाक्येन यः कर्ति, यः कोऽपि अर्थः विवक्षितः स्यात्। हेतुं विना अपि यस्य कस्यचित् सम्बन्धिनो लक्षणे अतिप्रसङ्गः स्यात् इत्युक्तं रूढे प्रयोजनाद्वापि, एतदेव उक्तं। हेतुं विना अपि, हेतुः रूढिः अथवा प्रयोजनं, हेतुं विनापि लक्षणा स्वीक्रियते अस्माभिः इति चेत् यस्य कस्यचित् सम्बन्धिनः अर्थः प्रतिपादितः स्यात्। गङ्गायां घोषः इति वाक्यस्य अर्थः स्वर्गे गङ्गा प्रवहति इति अर्थः इत्यपि स्यात्। यः कश्चित् अर्थः स्फूर्तः स्यात्। गङ्गायां घोषः, वृक्षेषु पुष्पाणि सन्ति इति अर्थः। एवं यः कोऽपि अर्थः उक्तः स्यात्। सम्बन्धः कः? कन्नडभाषायां लोकोक्तिः अस्ति, पृष्ठाघाते दन्तपातः भवति वा? अत्र पृष्ठभागे अत्र कश्चन आगत्य आघातं कृतवान् पादेन, दन्ताः पतिताः। कः सम्बन्धः? आघातः मुखे कृतश्चेत् दन्तपातः शक्यः, तत् पृष्ठे पादाघातः कृतः, मुखे दन्तपातः, अस्मिन् लोके न भवति, स्वप्ने कदाचित् स्यात्। पृष्ठे पादाघातः, मुखे दन्तपातः, एवं सम्बन्धं विना किमपि स्यात्। चलचित्रे न भवति सत्यं, रजनीकान्तः कुर्यात् प्रसङ्गः, रजनीकान्त् तस्मात् हेतुं विना एव यः कश्चन अर्थः अस्माभिः स्वीक्रियते इति हठः कर्तुं न शक्यः, अतिप्रसङ्गः भवति। तस्मात् हेतुः आवश्यकः, रूढिः अथवा प्रयोजनम् आवश्यकं, तदा एव सः मुख्यार्थभङ्गम् अङ्गीकरोति। मुख्यार्थभङ्गः सम्भवतु, क्लेशः नास्ति, अन्यया शक्त्या अन्यः अर्थः लभ्यते, तेन वाक्यार्थः सिद्ध्यति, तेन वाक्यार्थेन कार्यं भवति। कार्यमत्र व्यवहारः सिद्ध्यति।
अत एव उक्तं रूढेः प्रयोजनाद्वापि रूढेः प्रयोजनाद्वासौ लक्षणा शक्तिरर्पिता अस्ति खलु। रूढेः प्रयोजनाद्वासौ रूढिः प्रयोजनमिति शब्दस्य पञ्चमी प्रयोगः, पञ्चमी विभक्तेः प्रयोगः। हेतुः द्योतः रूढिकारणाद्वा प्रयोजनकारणाद्वा यत्र मुख्यस्य अर्थस्य भङ्गः भवति ततः परं मुख्यार्थेन साकं येन केनचित् सम्बन्धेन सम्बद्धः प्रकृतवाक्यार्थप्रतिपादनसमर्थार्थः भवेत्। सः अर्थः यया शक्त्या प्रतिपाद्यते सा ईश्वरानुद्भाविता शब्दस्य अर्पिता वक्त्रा अर्पिता शक्तिः लक्षणा भवति। स्पष्टमुक्तवानस्ति, बहु स्पष्टमस्ति। एवं सरलं प्रतिपादनं ग्रन्थेषु न लभ्यते, बहु सरलं प्रतिपादनमस्ति। केचित्तु कर्मणि कुशलः इति रूढौ उदाहरन्ति। कर्मणि कुशलः इति वाक्यम्। अयं जनः कर्मणि कुशलः, यत्किञ्चित् कार्यमस्तु अयं कुशलः। कुशलशब्दः कोशेऽपि चतुरः इत्यस्मिन् अर्थे प्रयुज्यते। चतुरः, कुशलः, दक्षः। अयं कर्मणि कुशलः इति प्रयोगः। अत्र केचित् विद्वांसः अत्र रूढिलक्षणा अस्ति इति वदन्ति। रूढिमूला लक्षणा अस्ति इति केचित् अभिप्रयन्ति, रूढौ उदाहरन्ति। केचित् के भवन्ति? ते ज्येष्ठाः भवन्ति। नामग्रहणं क्रियते चेत् पूर्वद्वेषः अस्ति, अतः खण्डनं क्रियते इति उच्यते। केचित् ये प्रतिपादितवन्तः ते गोष्ठ्यां यदि स्युः तर्हि जानन्ति हो मया एव उक्तम् इति जानन्ति। आह्वानं कृतम् अस्माभिः, ते तु कश्मीरीयाः भवन्ति। तत्र ट्रैन् यानं लभ्यते इति नास्ति, कदाचित् टिकेट् न लभ्यते, वेटिङ्ग् लिस्ट् भवति। यदि ते इदानीम् अत्र गोष्ठ्यां स्युः, बहवः सन्ति, सहस्रशः पंडिताः सन्ति, गणना कर्तुं न शक्या। इदं ये प्रतिपादितवन्तः तेपि यदि स्युः इदानीं ते अवश्यं जानन्ति मया प्रतिपादितं वस्तुतः इदानीं मामेव खण्डयति। इदानीं तेषां भयम् आरभ्यते। शास्त्रे वादिभयं भर्तृहरिणा उक्तं, वादिभयमस्ति। तेषाम् आशयः कः अस्ति दर्शयति। तेषाम् अयम् अभिप्रायः कुशां लाति इति व्युत्पत्तिलभ्यः कुशग्राहिरूपो मुख्यः अर्थः प्रकृते असम्भवन् विवेचकत्वादि साधर्म्यसम्बन्धसम्बन्धिनं दक्षरूपमर्थं बोधयति। कुशलः कुशान् लाति इति कुशलः। कुशः भवद्भिः ज्ञायते, पूजादि कर्मसु प्रयुज्यते कुशः। दर्भः इत्यपि उच्यते। कुशलः कुशं भवान् तत् छिन्नवान् वा कदाचित्? कुशं न छिन्नं तर्हि न जानाति। यज्ञादिकं भवान् स्वयं करोति चेत् जानाति कुशः कीदृशः भवति, कथं तस्य कर्तनं कर्तव्यं। भवान् गत्वा कुशम् एवं गृहीत्वा एवं छिनत्ति चेत् रक्तं भवति, हस्तमेव छिन्नं भवति। कुशस्य पार्श्वद्वये किमुच्यते? धारा भवति। धारा, खड्गधारा इत्युच्यते, तथा धारा भवति। अस्माकं ब्लेड् भवति खलु, ब्लेड् मध्ये किञ्चित् एवं स्पर्शः भवति चेत् कर्तितं भवति।
तथैव भवति, किन्तु तत् दृढमूलं भवति। एवं त्रुटनं कर्तव्यं यदा क्रियते झटिति छिन्नं भवति, पुनः बहु स्वीकरणीयं भवति, 1 2 3 इति न, बहु आवश्यकं भवति, बहु कर्तनीयं भवति हस्तेन। छुरिकया कर्तनं छुरिकया कर्तनं न कर्तव्यं, छुरिकया कर्तनं क्रियते चेत् यागे तत् न प्रयोक्तव्यं, हस्तेन एव छेत्तव्यम्। गुरुः शिष्यं तत्र प्रेषयति, कुशम् आनयामि, गत्वा एवं कृतवान्, रक्तः भवति हस्तः, रक्तसिक्तः हस्तः, अन्यः गतः न भवति। अपरः गत्वा किञ्चिदपि क्षतिं विना एव दर्भस्य किमुच्यते भारमेव आनीतः। चतुरः कथं हस्तः तत्र प्रसारणीयः, कथं छेदः कर्तव्यः, तत्र कस्मिन् पार्श्वे किं कर्तव्यं सम्यक् जानाति। कुशान् अयं लाति आनयति, कुशान् अयम् अयं कुशलः। सप्ताहात् परं कश्चन यागः कर्तव्यः इति जातं, कः समानयति कुशम् इति प्रश्नः। कुशलः कुशान् लाति, अन्यैः न शक्यते, तत् न्याक् नास्ति। कुशान् लाति इति व्युत्पत्त्या कुशलः इति शब्दः, कुशानेता, कुशानाम् आहर्ता इति मुख्यार्थः। ततः परम् इदानीम् अस्माभिः प्रयुज्यते, कस्मिन् अर्थे प्रयुज्यते? चतुरः इत्यस्मिन् अर्थे प्रयुज्यते। चतुरः इति अर्थे लक्षणा भवति, मुख्यार्थः। कः सम्बन्धः अस्ति? सादृश्यसम्बन्धः। विवेचकत्वादि सादृश्यमस्ति। कुशानेता, कुशान् यथा अत्यन्तं बुद्धिकार्येण बौद्धिकशक्त्या सह कुशं छिनत्ति, एवमेव प्रयोक्तव्यमिति चातुर्येण छिनत्ति, तथा एषः अपि यत्किञ्चित् कर्मणि चातुर्येण कार्यं करोति, तस्मात् कर्मणि कुशलः। चातुर्यादि सादृश्येन कुशलः इति भवति। रूढिः तथा अस्ति। कुशलशब्दस्य मुख्यः अर्थः कुशानेता, कुशाहर्ता। रूढिकारणात् लाक्षणिकः अर्थः कार्यदक्षः, कार्यचतुरः इति अर्थः। सम्यक् अस्ति खलु? सम्यक् उक्तः, व्युत्पत्तिपूर्वकम् उक्तवान्, सम्यक् उक्तः। कुशान् लाति इति व्युत्पत्तिलभ्यः कुशग्राहिरूपः मुख्यः अर्थः। सत्यं कर्मणि कुशलः इति उच्यते चेत् कुशग्राही, कुशग्राही इति मुख्यः अर्थः। तो शब्दस्य व्युत्पत्तिरेव तथा खलु, कुशान् लाति। तर्हि रूढौ उदाहरन्ति इति कथयति पुनः। कुशलशब्दः कर्मणि कुशलः इति प्रयुक्ते रूढिमूलालक्षणा अस्ति इति केचन अभिप्रयन्ति। ते यदि मूर्खाः तर्हि तेषां वाक्यम् उन्मत्तवाक्यवत् परित्यज्यते, तेपि विद्वांसः। तस्मात् तादृशानां वाक्यं किञ्चित् परिशीलनीयं भवति।
तदा ते उक्तवन्तः अत्र अत्र कर्मणि कुशलः इति। कस्मिन् कर्मणि इत्युक्ते उद्यानकर्मणि कुशलः इत्युक्ते उद्यानकर्मणि कुशलः कथं भवति? कुशलः चतुरः इत्यर्थः। उद्यानकर्मणि अयं कुशलः, कुशानयनं तत्र नास्ति, तथापि कुशलः इति प्रयोगः। कथमेतत्? तर्हि कुशग्राहिरूपः मुख्यार्थः भग्नः, मुख्यार्थभङ्गः। इदानीं मुख्यस्य वाच्यस्य अन्यस्य अर्थस्य च सम्बन्धः स्वीकरणीयः। तत् सम्बन्धेन लक्ष्यार्थः स्वीक्रियते। सादृश्यसम्बन्धेन सादृश्यं किं? विवेचकत्वादि साधारणधर्मः। सम्यक् विवेचनं करोति कार्यात् पूर्वं किं कर्तव्यं, कथं कर्तव्यं। विवेचकत्वादि सादृश्यसम्बन्धः। सादृश्यसम्बन्धेन चतुरः अथवा दक्षः भवति। किमपि प्रयोजनम् अस्ति इति चेत् प्रयोजनं नास्ति, बहुकालात् रूढिः, प्रयोगप्राचुर्यं, प्रसिद्धिः। प्रयोगप्राचुर्यात् रूढिः अत्र अस्ति। अयं गोसेवाकर्मणि कुशलः, अयं पूजाकर्मणि कुशलः, अयं गृहनिर्माणकर्मणि कुशलः, अयं पाककर्मणि कुशलः। पाककर्मणि कुशानयनं न भवति, अत एव मुख्यस्य अर्थस्य भङ्गः। दक्षता तु अस्ति, दक्षता आवश्यकी, चातुर्यम् आवश्यकं। चतुरः इति अर्थः स्वीक्रियते सादृश्यसम्बन्धः। अग्निर्माणवकः इत्यादिषु सादृश्यसम्बन्धमाश्रित्य एव अग्निसमानः अयं बालकः इति स्वीक्रियते, सादृश्यसम्बन्धः। रूढिः हेतुः। रूढिमूला लक्षणा भवति। प्रयोजनं नास्ति, लक्ष्यार्थः अयम्। प्रयोजनरूपार्थः कीदृशः भवति? गङ्गायां घोषः इत्यत्र लक्ष्यार्थः भवति गङ्गातीरे घोषः। इदानीं घोषः शीतत्व पावनत्वादि मान इदं प्रयोजनम्। अयं लक्ष्यार्थः। शीतत्वपावनत्वादिरूपः लक्ष्यार्थः न लक्ष्यार्थः। किमर्थं न लक्ष्यार्थः? शब्दबुद्धिकर्मणां विरम्य व्यापाराभावः इति नयेन लक्षणावृत्तिः गङ्गातीररूपं लक्ष्यार्थं प्रतिपाद्य विरता प्रयोजनरूपार्थं प्रतिपादयितुम् अक्षमा भवति। प्रयोजनरूपार्थप्रतिपादने तस्याः नास्ति सामर्थ्यं, कुण्ठितत्वात्। मुख्यमर्थं लक्ष्यमर्थं प्रतिपाद्य विरता। तर्हि प्रयोजनरूपार्थः वस्तुतः व्यञ्जनया लभ्यते, व्यञ्जनया भवति। प्रयोजनमूललक्षणा यत्र यत्र भवति तत्र तत्र व्यञ्जनया प्रयोजनरूपार्थस्य प्रतिपादनं नैव संशयः। लक्षणा प्रपञ्चे एव इत्थमस्ति। व्यञ्जनया प्रयोजनरूपार्थस्य प्रतिपत्तिः। लक्षणा एव करोतु न भवति। लक्ष्यरूपार्थं प्रतिपाद्य लक्षणावृत्तिः लक्ष्यभिन्नमर्थं न प्रतिपादयेत्। प्रयोजनरूपार्थमपि लक्षणाय प्रतिपादयतु इति त्वया आग्रहः क्रियते चेत्
अभिधा एव लक्ष्यार्थमपि प्रतिपादयतु। अभिधायाः कार्यं भिन्नं, निमित्तं भिन्नम्। अभिधायाः प्रवृत्तौ किं निमित्तं, सङ्केतः निमित्तं भवति। लक्षणायाः प्रवृत्तौ मुख्यार्थभङ्गादिकं निमित्तं, व्यञ्जनायाः प्रवृत्तौ प्रकरणादिकं निमित्तमस्ति। निमित्तं भिन्नं, तस्मात् वृत्तयः अपि भिन्नाः, वृत्तिलभ्या अर्थाः अपि भिन्नाः स्युः। अत्र प्रयोजनरूपार्थः नास्ति इत्यर्थः। कलिङ्गसाहसिकः इत्यस्ति। कलिङ्गसाहसिकः इति वाक्ये कलिङ्ग देशवासी साहसिकः इति अर्थः लब्धः। किं प्रयोजनं, किमपि नास्ति। भारतदेशः जयं प्राप्तवान्, देशः न प्राप्तवान्, वस्तुतः मुख्यार्थभङ्गः अस्ति। भारतदेशीयाः जनाः जयं प्राप्तवन्तः इति लक्ष्यार्थः। किं प्रयोजनं, किमपि नास्ति प्रयोजनं। गङ्गायां घोषः इत्यत्र न तथा, केस् किञ्चित् भिन्नमस्ति। लक्षणायाः यत् वाक्यमस्ति तत् वाक्यस्य उत्पत्तौ मूलतः प्रयोजनं किञ्चित् तादृशम् अर्थं स्फोरयितुं प्रकाशयितुम् ईदृशं वाक्यं करोति वक्ता। तर्हि गङ्गायां घोषः इत्यत्र प्रयोजनरूपार्थः अस्ति, कलिङ्गसाहसिकः इत्यत्र प्रयोजनं नास्ति। यतोहि लक्षणायाः प्रवृत्तौ तत्र रूढिः हेतुः, प्रयोजनरूपार्थः वक्तुं न शक्यते। तथैव अत्रापि इति ते विद्वांसः अभिप्रयन्ति। सत्यं प्रयोजनं लक्षणातः एव प्रतिपादनीयम् इति नास्ति। लक्षणायाः प्रवृत्तौ हेतुः कः इति प्रश्नः। लक्षणायाः प्रवृत्तौ हेतुः कः इति प्रश्नः। प्रयोजनं वक्तुः चित्ते अस्ति, प्रकरणं भवता ज्ञायते, स्पष्टं भवति। सर्वे स्वस्वग्रामस्य महत्त्वं वर्णितवन्तः। मम ग्रामस्य महत्त्वं वक्तव्यम्। भवतां ग्रामः कुत्र अस्ति भोः? प्रायः भवतां ग्रामः अत्यन्तं शून्यः स्यात्। कुत्र अस्ति इति पृष्टः। अरे अस्माकं ग्रामः न सामान्यः, कुत्र अस्ति इत्यादिकं मा पृच्छते। गङ्गायाम् अस्ति। इदानीं वक्तुः चित्ते किम् अस्ति, ग्राममहत्त्वं प्रतिपाद्यं खलु, प्रयोजनं। गङ्गायाम् अस्ति इति वाक्यप्रयोगः, मुख्यार्थः भग्नो जातः। सर्वे जानन्ति गङ्गायां नाम पुरतः पश्यति चेत् गङ्गायाम् अस्ति इव भाति, न गङ्गायां। सूर्यः पतन् इव दृश्यते, पतन् जानन्ति जनाः। गङ्गातीरे, गङ्गा समीपे वा, तीरे इत्यपि वा ते जानन्ति, गङ्गा समीपे एव अस्ति। गङ्गायाः प्रभावः अस्ति, सः पूर्णतया अस्मिन् ग्रामे अपि फलति। गङ्गायां किं किम् अस्ति, शीतत्वं पावनत्वं ग्रामेपि लभ्यते। सः न लक्ष्यार्थः, प्रयोजनरूपार्थः न लक्ष्यः। यदि लक्ष्यः इति स्वीक्रियते, अत्रापि मुख्यार्थभङ्गः वक्तव्यः। कथं मुख्यार्थभङ्गः तत्र नैव भवति। गङ्गातीरे घोषः इति वाक्ये मुख्यार्थभङ्गम् उक्त्वा, तोहि मुख्यार्थभङ्गं विना लक्षणायाः प्रवृत्तिः न सम्भवति। तस्मात् अत्र यथा मुख्यार्थभङ्गद्वारा अस्माभिः
एषः लक्ष्यार्थरूपेण स्वीकृतः, तथा अत्रापि मुख्यार्थभङ्गम् उक्त्वा लक्ष्यार्थः स्वीकरणीयः। अत्र मुख्यार्थभङ्गः वक्तुमेव न शक्यः, कथं लक्ष्यार्थः भवति सः? प्रयोजनरूपी अर्थः लक्षणया लभ्यः इति नास्ति। लक्षणायाः मूलतः प्रवृत्तौ बीजम्। तथा न दृश्यते। सत्यं। तथैव तत् प्रयोजनरूपार्थ व्यञ्जनया एव लक्ष्यः न भवति। तो सः लक्षणायाः उन्मीलने हेतुर्भवति। सः लक्षणया एव लभ्यः इति तु नास्ति। यथा रूढिः लक्षणातः एव न उत्पन्ना, लक्षणायाः उत्पत्तौ हेतुर्भवति रूढिः। तथा लक्षणानाम् इत्थं मुख्यार्थभङ्गात् परं मुख्यार्थेन साकं येन केनचित् सम्बन्धेन सम्बद्धं पुनः वाक्यार्थ निष्पादनक्षमम् अपरम् अर्थं या शक्तिः प्रतिपादयति सा लक्षणम्। तर्हि इदानीं किं जातं? केचित् पंडिताः कर्मणि कुशलः इति रूढौ उदाहरन्ति। तेषाम् अयमभिप्रायः कुशां लाति इति व्युत्पत्तिलभ्यः कुशग्राह्यरूपः मुख्यः अर्थः प्रकृते असम्भवन् प्रकृते न सम्भवति। कर्मणि अयं कुशलः इति उच्यते। कर्म पाककर्म इति स्वीकुर्मः। पाककर्मणि अयं कुशलः, पाककर्मणि कुशानयनं न भवति। तस्मात् कुशग्राह्यरूपः मुख्यार्थः भज्यते, न सम्भवति यत्र। तेन ततः परं किं भवति? विवेचकत्वादि साधर्म्य संबंध संबंधिनं दक्षरूपमर्थं बोधयति। विवेचकत्वादि साधर्म्य संबंधः येन अर्थेन साकं संभवति तं दक्षरूपमर्थं स्वीकरोति। लक्षणावृत्तिः तमर्थं प्रतिपादयति, अभिधान प्रतिपादयति, मुख्यमर्थं प्रतिपादयति विरता। कुशग्राह्यरूपं मुख्यमर्थं प्रतिपादयति, विरता अस्ति अभिधा, सा तु न प्रतिपादयति, अन्यमर्थं न प्रतिपादयति, लक्षणा प्रतिपादितवती। तस्मात् अयं पाककर्मणि दक्षः इति अर्थः लब्धः। सः लाक्षणिकः इति जातं, न मुख्यार्थः। बहु सम्यक् उक्तम्। व्युत्पत्तिपूर्वकं शब्दस्य निरूपणं कृतम्। तदन्ये न मन्यन्ते। दर्पणकारः एकवारं जलं पीतवान्, तदन्ये न मन्यन्ते। एवं व्युत्पत्तिपूर्वकं सर्वं प्रदर्शितमस्ति खलु। हिरण्मयेन पात्रेण सत्यस्यापिहितं मुखम्। सुन्दरवाक्येन भवन्तः सत्यम् आच्छादितवन्तः। हिरण्मयेन पात्रेण सत्यस्य मुखं पिहितं जातम्, अपिहितम्। अपि इत्युपसर्गः अस्ति खलु, अपिधानं पिधानम् इति उच्यते। तथैव अस्ति, तद् अन्ये न मन्यन्ते। अन्ये नाम वयम् इत्यर्थः। अस्मादृशाः न अङ्गीकुर्वन्ति। कुशग्राह्यरूपार्थस्य व्युत्पत्तिलभ्यत्वे अपि दक्षरूपस्यैव मुख्यार्थत्वात् अन्यद्धि शब्दानां व्युत्पत्तिनिमित्तम् अन्यच्च प्रवृत्तिनिमित्तम्।
सत्यं बहु सम्यक् उक्तवान्। कश्मीरपण्डितानां समूहः यः आसीत् गोष्ठ्यां किमपि नोट्स् कुर्वाणा एव अन्यत् किमपि कुर्वन्ति, वाक्यमेव न शृण्वन्ति, दर्पणकारस्य वाक्यं न शृण्वन्ति, लज्जा भवति। बहु सरलमस्ति एतत्। शब्दस्य व्युत्पत्तिलभ्यः अर्थः अन्यः, प्रवृत्तिलभ्यः अर्थः अन्यः। प्रवृत्तिलभ्यः नाम प्रयोगप्राचुर्यकारणात् लभ्यः अर्थः। तेन अर्थेन एव सः प्रवृत्तो भवति व्यवहारे, सः अर्थः प्रवृत्तिलभ्यः। व्युत्पत्तिलभ्यः इति कश्चन अर्थः, प्रकृतिप्रत्ययाभ्यां लभ्यः अर्थः। तत् पृथक् पृथक् दृश्यते लोके। अत्र दक्षरूपः अर्थ एव कुशलशब्दस्य मुख्यः अर्थः इति स्वीकरणीयः। कुशलः इति अर्थः सोऽपि मुख्यः स्यात्, सोऽपि मुख्यः स्यात्, न मुख्यः इति न उच्यते, सोऽपि स्यात्। अयमपि एषः मुख्यः, दक्षरूपार्थ एव मुख्यः। यतोहि दक्षरूपार्थेन एव अयं व्यवहारे प्रवृत्तः। कुशग्राहिरूपार्थस्य व्युत्पत्तिलभ्यत्वे अपि कुशग्राही इति अर्थः व्युत्पत्त्या लब्धुं शक्यः अपि दक्षरूपः अर्थः एव अत्र मुख्यः इति मन्तव्यं। वाच्यार्थः दक्षरूपार्थः कुशलशब्दस्य। तस्मात् कर्मणि पाककर्मणि कुशलः इति वाक्ये लक्षणा न भवति, न लक्षणा स्वीकरणीया। शब्दानां व्युत्पत्तिनिमित्तम् अन्यद् भवति, प्रवृत्तिनिमित्तम् अन्यद् भवति। व्युत्पत्तेः मूलं किमपि भिन्नं भवति, किन्तु शब्दप्रयोगस्य निमित्तम् अन्यद् भवति, प्रवृत्तिनिमित्तम् अन्यत्। तदा ते एतत् त्वया उच्यते इति केचन तमुक्तवन्तः। एतत्तु त्वया उच्यते, व्युत्पत्तिलभ्यः अर्थ एव मुख्यः, व्युत्पत्तिलभ्यः अर्थ एव मुख्यः। प्रयोगप्राचुर्यलब्धः अर्थः न मुख्यः इति त्वया उच्यते चेत् इति वयं हठात् स्वीकुर्मः इति वदन्ति केचन। तदर्थम् उक्तवान्, यदि व्युत्पत्तिलभ्यः अर्थ एव प्रधानः मुख्यार्थः, तद्भिन्नः लक्ष्यार्थः इति त्वया उच्यते चेत् गौः शेते इति वाक्यं। गौः शेते तस्मिन् वाक्ये परिशील्यमाने गोशब्दः यः कर्तृत्वेन अस्ति, तत्र गमेर् डौः इति औणादिकसूत्रेण डौ प्रत्ययः भवति। औणादिकप्रत्ययः गत्यर्थकः गमधातुः, तस्य डौ प्रत्ययः क्रियते चेत् गौः इति शब्दः निष्पद्यते। इदानीं व्युत्पत्तिमूलकतया कः अर्थः इति चेत् गमनशीलः गौः स्यात्। तर्हि कश्चन कथयति गौष्येते, गौष्येते इति वाक्ये मुख्यार्थभङ्गप्रसङ्गः स्यात् गोशब्दस्य शयनक्रियायां योग्यता न भवति, गत्यर्थकधातुतः निष्पन्नः। गमनशीलस्य एव गौः इति प्रयोगः कर्तव्यः। पश्यतु कथमागतम्। गौष्येते, गौश्चरति न वक्तव्यम्। यदि वक्तव्यं तर्हि लक्ष्यार्थस्वीकारपूर्वकं वक्तव्यं, किन्तु अत्र मुख्यार्थः भग्नः इति केनचिदपि न अनुभूयते। गौष्येते इति वाक्ये मुख्यार्थः भग्नः इति न अनुभूयते। व्युत्पत्तिलभ्यः अर्थः अस्ति इति कारणात् केवलं स एव वाच्यार्थः मुख्यार्थः इति आग्रहः न कर्तव्यः।
व्युत्पत्तिलभ्यः अर्थः अस्ति, लभ्यते, सोऽपि मुख्यः भवति। कस्यचित् शब्दस्य बहवः मुख्याः अर्थाः भवन्ति। हरिशब्दस्य बहवः मुख्याः अर्थाः सन्ति। पयः इति चेत् क्षीरं जलम्, अर्थद्वयम्। भवतु काक्षति। वनम् इति चेत् जलम् अरण्यम्, अर्थद्वयम्। वनम् इति शब्दस्य भवतु। उत्पत्तिलभ्यः अपि मुख्यः, प्रवृत्तिलभ्यः अपि मुख्यः। तस्मात् कर्मणि कुशलः इति ये लक्षणान् स्वीकुर्वन्ति ते साधुदर्शिनः न भवन्ति। कल्पितं किमपि रात्रिकाले ओ एवमस्ति, उत्पत्तिलभ्यार्थः भवति, एवं भवति, ग्रन्थं कृतवान्, किन्तु परीक्षा न कृता। परीक्षणे क्रियमाणे अत्र लक्षणा एव न भवति। यदि लक्षणा स्वीक्रियते, पाककर्मणि अयं कुशलः इत्यादि वाक्ये अपि लक्षणा यैः स्वीक्रियते, तैः गौष्येते इत्यादि वाक्येषु अपि लक्षणा स्वीकरणीया। लक्षणा अस्माभिः स्वीक्रियते, गौष्येते इत्यत्रापि लक्षणा स्वीक्रियते। भवान् किं प्रतिपादयति? वयं पण्डितानां गोष्ठ्यां भवतां स्थानमस्ति इति इतः परं न स्वीकरोतु। भवतां स्थानं मूर्खाणां गोष्ठ्यां स्यात्। येषां मतिः बुद्धिः भवति तेषां नियमः शक्यः, अबुद्धीनां नियमः न भवति, निरङ्कुशाः भवन्ति। तेषां व्यवहारः शास्त्रे न प्रतिपाद्यते, बुद्धिमतां व्यवहारः शास्त्रे प्रतिपाद्यते। मूर्खाणां व्यवहारस्य आनन्त्यं भवति, तत् शास्त्रे अस्वीकार्यं भवति। यदि भवान् बुद्धिमतां गोष्ठ्यां स्थातुम् इच्छति तर्हि एतेन मार्गेण आगच्छति। गौष्येते इत्यत्रापि लक्षणा बुद्धिमन्तः न स्वीकुर्वन्ति। एवं बहुत्र अस्ति। सरति इति सूर्यः इत्युच्यते। सरति इति सूर्यः तात् गमनशीलः इति अर्थः स्यात्। सूर्यः प्रकाशते लक्षणा स्यात्। गमनशीलस्य प्रकाशार्थे प्रयोगात्। न भवति। व्युत्पत्तिलभ्यः अर्थः अन्यः, प्रवृत्तिनिमित्तकः अर्थः अन्यः। एतद्द्वयमपि स्वीकृत्य गौ वाच्यार्थौ अस्य शब्दस्य इति स्वीकरोति, तथा स्वीकरोति। किन्तु अयमेव वाच्यार्थः ततः भिन्नः लक्ष्यार्थः भवति इति यत् प्रतिपादनं कृतं कर्मणि कुशलः इत्यत्र कुशान् लाति इति व्युत्पत्त्या कुशानेता मुख्यः अर्थः, दक्षरूपार्थस्तु विवेचकत्वादि सादृश्यसम्बन्धेन लभ्यते। सः लक्ष्यः रूढिमूलालक्षणात् अत्र अस्ति इति यत् प्रतिपादितं तत् असमीचीनं भवति। के प्रतिपादितवन्तः? इदानीं केचन जनाः निर्गताः वक्तुं शक्यते। काव्यप्रकाशकारैः वृद्धानां दोषः न वक्तव्यः।
व्युत्पत्तिमध्ये अर्थमेव नास्ति। जलादिषु तु अस्ति, तत्र नास्ति।